ॐ इषयेत्वोर्जेत्वा वाजवस्थो वाजवस्थदेवो वस्सविता प्रार्पयतु श्रेष्ठतमाय कर्मण आप्यायध्वमग्निजा देवभागमूर्जस्वती प्रजस्वती प्रजापतिर्नमीमायक्ष्मामावस्तेन ईशतमागजगोसो रुद्रस्य हेतिः परिवावृणक्तु ध्रुवा अस्मिन् गोपतौ स्यात् भक्तिर्यजमानस्य पशून्वाहि देवसवितः सवितर्देवदेव सवितरेतदेतत्सवितर्देवदेव सवितरेतत् सवितरेतदेतत्सवितः सवितरेतत्तेतदेतत्सवितः सवितरेतत्ते एतत्तेत एतदेतत्ते प्रप्रत एतदेतत्ते प्रप्रतेते प्राह प्रतेते प्राह प्रप्राह तत्तदाह प्रप्राह तत् ब्रह्मा ब्रह्मा बृहस्पतिर्यत बृहस्पतिर्ब्रह्मा बृहस्पतिर्ब्रह्मा ब्रह्मा बृहस्पतिर्ब्रह्मा युष्मत्या आयुष्मत्या ब्रह्मा बृहस्पतिर्ब्रह्मा युष्मत्या युष्मत्या आयुष्मत्या ब्रह्मा ब्रह्मा युष्मत्या रथ रथ आयुष्मत्या ब्रह्मा ब्रह्मा युष्मत्या रथः आयुष्मत्या रथ रथ आयुष्मत्या आयुष्मत्या रथो मामर्च आयुष्मत्या आयुष्मत्या रथो मामर्च रथो मागातगातमर्च रथो मागाता मागातगातमागाततनोपात्तनोपात्तनोपात्तगातगाततनोपात् साम्नः साम्नस्तनोपात् गातगाततनोपात् साम्नः साम्नः साम्नस्तनोपात्तनोपात् साम्नः सत्याः सत्याः साम्नस्तनोपात्तनोपात् साम्नः सत्याः तनोपातिति तनोपात् साम्नः सत्याः सत्याः साम्नः साम्नः सत्यावो वः सत्याः साम्नः साम्नः सत्यावः सत्यावो वः सत्याः सत्याव आशिष आशिषो वः सत्याः सत्याव आशिषः आशिष आशिषो वो वः आशिषः सन्तु सन्वाशिषो वो वः आशिषः सन्तु आशिषः सन्तु सन्वाशिष आशिषः सन्तु सत्याः सत्याः सन्वाशिष आशिषः सन्तु सत्याः आशिष इत्याशिषः सन्तु सत्याः सत्याः सन्तु सन्तु सत्या आकूतज आकूतजः सत्याः सन्तु सन्तु सत्या आकूतजः सत्या आकूतज आकूतजः सत्याः सत्या आकूतज ऋतभृतमाकूतजः सत्याः सत्या आकूतज ऋतम् आकूतज ऋतमृतमाकूतज आकूतज ऋतं च धर्तमाकूतज आकूतज ऋतं च आकूतज इत्याकूतजः ऋतं च धर्तमृतं च सत्यगो सत्यं धर्तमृतं च सत्यं च सत्यगो सत्यं च सत्यं च सत्यं च सत्यं च सत्यं च सत्यगो सत्यं च वदत वद च सत्यगो सत्यं च वदत च वदत वदत च वदत स्तुत स्तुत वदत च वदत स्तुत वदत स्तुत स्तुत वदत वदत स्तुत देवस्य देवस्य स्तुत वदत वदत स्तुत देवस्य देवस्य स्तुत स्तुत देवस्य सवितुः सवितुर्देवस्य स्तुत स्तुत देवस्य सवितुः देवस्य सवितुः सवितुर्देवस्य देवस्य सवितुः प्रसवे प्रसवे सवितुर्देवस्य देवस्य सवितुः प्रसवे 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 सवितुः सवितुः प्रसवे स्तुतस्य स्तुतस्य प्रसवे सवितुः सवितुः प्रसवे स्तुतस्य प्रसवे स्तुतस्य स्तुतस्य प्रसवे प्रसवे स्तुतस्य स्तुतज्ञ स्तुतज्ञ स्तुतस्य प्रसवे प्रसवे स्तुतस्य स्तुतं प्रसव इति प्रसवे
स्तुतस्य स्तुतवस्य स्तुतस्य स्तुतवसे स्तुतमस्योर्जमोर्जमसि स्तुतमस्योर्जम् अस्योर्जमोर्जमस्यस्योर्जं मह्यं मह्यमोर्जमस्यस्योर्जं मह्यम् मह्यमोर्जमोर्जमोर्जं मह्यग्रस्तुतं मह्यमोर्जमोर्जमग्रस्तुतं मह्यग्रस्तुतं मह्यं मह्यग्रस्तुतं दुहान् दुहागस्तुतं मह्यं मह्यग्रस्तुतं दुहान् दुहागस्तुतं दुहामा दुहागस्तुतं दुहामा दुहान् दुहामा मामा दुहान् दुहामा स्तुतस्य मामा स्तुतस्य मामा स्तुतस्य मामा स्तुतस्य स्तुतं गम्यात् स्तुतं गम्यात् शस्त्रस्य गम्यात् स्तुतं गम्यात् शस्त्रस्य गम्यात् शस्त्रस्य शस्त्रमस्य शस्त्रमस्योर्जमोर्जमसि शस्त्रमस्योर्जम् इष्टेन रो ब्रह्मणा वः पितृणा अच्छमभ्यजन्न किलारिषाद्धा चक्वरेषु बृहतारवेणा इन्द्रेषु श्ममदधाथा वसिष्ठा भावकानः सरस्वती वाजेभिर्वाजिनीवती यज्ञं वष्टुधिया वसुः सरस्वत्यभिराने शिवस्यः आपस्फरीः पयसा मन